परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमो नमः। जय जगन्नाथ। सर्वेभ्यो नमो नमः। मम नाम पूर्णिमा साहू। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाशास्त्री प्रथम वर्ष पठामि। मम अद्य विषयः प्रबन्धनस्य सम्पृक्तये प्रबन्धनस्य सौखिकप्रबन्धनस्य सिद्धान्तः। मम मार्गदर्शक पलाशमण्डल महोदयो। मम अद्य विषयः प्रथमः जानीमः किं नाम प्रबन्धनं। प्रबन्धन नाम निश्चित उद्देश्य प्राप्तये नियुक्तानां मानव संसाधनानां सम्पादित भौतिक संसाधनानां च उपयोग भवति। प्रबन्धे फलप्राप्तये कार्यकारी प्रयासः निधीयन्ते न तु विचारशील प्रयासः। अनन्तरं मानव भौतिक संसाधनानां प्रयोगो निर्देशानां समन्वयिकं प्रशासनं सम्प्राप्यन्ते। अनन्तरं प्रबन्धने कुशलता भवति। तर्हि अनन्तरं प्रबन्धने सर्वदा नियन्त्रित भवति। अनन्तरं वयति प्रबन्धस्य सम्पृक्तयोपरि किञ्चित् वदामि। प्रशासनेन निर्धारितानां नीतीनाम् उद्देश्यानां च साफल्यं केवल प्रशासन उपरि निर्भर करोति। यतः प्रशासनेन निश्चित उद्देश्यानां प्राप्तये सुदृढ योजनानि निर्माति चेत् अपि प्रभावात् अस्माकस्य प्रबन्धस्य अभावकारणेन उद्देश्यप्राप्ति असम्भवः भवति। अनन्तरं सौखिकप्रबन्धनस्य सिद्धान्तोपरि किञ्चित् वदामि। शिक्षा संस्थानेषु मानव भौतिक संसाधनानां प्रयोगः कथं करणीयम् इति शिक्षा प्रशासन एव निर्णयः स्वीकृतवन्तः। संसाधनं रुचिप्राधान्यम् अनन्तरं सौखिक कार्यवर्गीकरणं संसाधनमध्ये समन्वय सम्पादनम् अनन्तरं प्रबन्धे लोकतन्त्रानुसारं विकेन्द्रीकरणम् अनन्तरं संसाधनं कार्यदक्षता प्रधानं तर्हि अनन्तरं कार्यस्य नैसर्गिकतानुसारं प्राथमिकता निर्धारणं सौखिककार्यक्रमाणाम् आयोजनं सर्वेषां संसाधनमध्ये सहयोग समयोच अनन्तरम् अनभीष्ट कार्यक्रमाणाम् उपरि निर्णयः स्वीकृतवन्तः। कार्यक्रमाणाम् उपरि नियन्त्रणं संसाधनानां प्रयोगो सौखिक प्रबन्धः केचन सिद्धान्ता अनुपाल्यन्ते। अनन्तरं मानव संसाधनानां व्यक्तित्व क्षमता नाम प्रतिष्ठां च सम्पादनम्। अनन्तरं सौखिकप्रबन्धनस्य आवश्यकता उपरि किञ्चित् वदामि। शिक्षा प्रशासनेन निर्धारितानां नीतीनाम् उद्देश्यानां क्रियान्वयन सम्पादनं च सौखिक प्रशासनेन निर्धारितानां पाठचर्या क्रियान्वयनम्। अनन्तरं शिक्षा प्रशासनस्य निर्देशानुसारं शिक्षा संस्थानेषु कार्यक्रमाणां सम्पादनाय अनन्तरं शिक्षा संस्थानेषु परीक्षणमायोजनम् अनन्तरं छात्राणां निष्पादनस्य मूल्याङ्कनं शिक्षा प्रशासनस्य नियन्त्रणस्य निर्देशानुसारं भौतिक संसाधनानां